अथ भाजनस्थलम् समस्तजगदण्डानां सर्गस्थित्यन्तकारणं विमर्शो भासते यत्र तद्भाजनमिहोच्यते विमर्शाख्या पराशक्तिः विश्ववैचित्र्यकारिणी यस्मिन् प्रतिष्ठिता ब्रह्मा तदिदं विश्वभाजनम् अन्तःकरणरूपेण जगदङ्कुररूपतः यस्मिन् विभाति चिच्छक्तिः ब्रह्मभूतः स उच्यते यथा चन्द्रे स्थिरा ज्योत्स्ना विश्ववस्तु प्रकाशिनी तथा शक्तिर्विमर्शात्मा प्रकारे ब्रह्मणि स्थिता आकारः शिव आख्यातो हकारः शक्तिरुच्यते शिवशक्तिमयं ब्रह्मा स्थितमेकमहं पदे अहन्तां परमां प्राप्य शिवशक्तिमयीं स्थिरां ब्रह्मभूयं गतो योगी विश्वात्मा प्रतिभासते वृक्षस्थं पत्रपुष्पादि वटबीजस्थितं यथा तथा हृदयबीजस्थं विश्वमेतत्परात्मनः इति भाजनस्थलम्।